श्रीवेङ्कटेश्वरवज्रकवचस्तोत्रम् मार्कण्डेय उवाच। नारायणपरब्रह्म सर्वकारणकारणं प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु। प्राणेशः प्राणनिलयः प्राणं रक्षतु मे हरिः। आकाशराट्सुतानाथ आत्मानं मे सदावतु। देवदेवोत्तमः पायाद्देहं मे वेङ्कटेश्वरः। सर्वत्र सर्वकार्येषु मङ्गं भाजानिरीश्वरः। पालयेन्मामकं कर्म साफल्यं नः प्रयच्छतु। य एतद्वज्रकवचमभेद्यं वेङ्कटेश्वरः। सायं प्रातः पठेन्नित्यं मृत्युः तरति निर्भयः। इति श्रीमार्कण्डेयविरचित श्रीवेङ्कटेश्वरवज्रकवचस्तोत्रम् सम्पूर्णम्। ॐ नमो वेङ्कटेशाय। ॐ नमो वेङ्कटेशाय। ॐ नमो वेङ्कटेशाय।